श्रीमन्त्रराजपदस्तोत्रम्। श्री ईश्वर उवाच। वृत्तोत्फुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुम् उग्रं नमाम्यहम्। सर्वैरवध्यतां प्राप्तं सबलौघं द्वितेसुतं नखाग्रैशकलीचक्रे यस्तं वीरं नमाम्यहम्। पदावष्टब्दपादालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टधिशं महाविष्णुं नमाम्यहम्। ज्योतिं शर्केन्दुनक्षत्रज्वलनाधीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवश्चैव यस्य रूपं महात्मनः महासठं महाधंष्ट्रं तं नृसिंहं नमाम्यहम्। यन्नामस्मरणात् भीता भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्ट यस्तं भद्रं नमाम्यहम्। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुघ्नान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनम् त्यक्तदुःखोऽखिलान् कामान् नश्यन्तं तं नमाम्यहम्। दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि देदासः इति मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयम् त्रिसन्ध्यं यः पठेत् तस्य श्रीर्विद्यायुश्च वर्धते। श्रीमन्त्रराजपदस्तोत्रं समाप्तम्।